उत्तिष्ठोत्तिष्ठ विनायका उत्तिष्ठ गौरीतनया उत्तिष्ठ स्कन्दाग्रजा त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ विनायका उत्तिष्ठ गौरीतनया उत्तिष्ठ स्कन्दाग्रजा त्रैलोक्यं मङ्गलं कुरु। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्यामाकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितं प्रपन्नाः श्रीविघ्ननायक विभो तव सुप्रभातम्। अत्र्यादिसप्तऋषयः समुपास्य सन्ध्यामाकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितं प्रपन्नाः श्रीविघ्ननायक विभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेळपूगद्रुमादिसु मनोहर पालिकानाम् अवाति मन्दमनिलः सह दिव्यगन्धैः श्रीशिवगणाधिप विभो तव सुप्त्वा सलीलमथ केलिशुकाः पठन्ति श्रीविनायकस्वामी विभो तव सुप्रभातम्। तन्त्री प्रकर्ष मधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषा समग्र सकृत्कर चारुरम्यं श्रीविघ्नेश्वर देव विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्ध झङ्कार गीत निनदैः सह सेवनाय निर्यूत्युपान्त सरसी कमलोदरेभ्यः श्रीवक्रतुण्ड देव विभो तव सुप्रभातम्।